तर्हि यत् किमपि वयं पठितवन्तः ततः वयं अग्रे चलामः। कल हम लोगों ने जहां तक पढ़ा था, अब उससे आगे की ओर हम लोग चलेंगे। तो हम लोग जो है कल अब आज पढ़ेंगे बहुवचनस्य प्रयोगः कथं। देवः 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 देवाः वदन्तु। देवाः। हम्म। व्याघ्रः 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 व्याघ्राः। व्याघ्राः व्याघ्राः। व्याघ्राः कुक्कुराः। घटाः। घटाः वृक्षाः। वृक्षाः स्यूताः। स्यूताः चटकाः। जटकाः कस्यापि गृहात् बहु ध्वनिः आगच्छति, म्यूट् कुर्यात् सः, अथवा अहमेव स्वयमेव भवन्तः म्यूट् कुर्वन्ति चेत् वरम्, अन्यथा तु अहम् आगमिष्यामि एव। एकनिमेषं तिष्ठन्तु। मालाः। माला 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 मालाः। मालाः आधानिका। आधानिका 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 आधानिकाः। आधानिकाः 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 शाटिका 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 शाटिकाः। शाटिकाः द्विचक्रिकाः। द्विचक्रिकाः कुञ्चिका। वदन्तु बहुवचने। कुञ्चिकाः आम्। चिका सान्द्रमुद्रिका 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 किं भविष्यति? मुद्रिकाः सान्द्रमुद्रिकाः आम्। देवी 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 देव्यः। देव्यः आम् देव्यः। यथा देव्यः। ईकारान्तमध्ये किञ्चित् परिवर्तनं भवति तथैव अस्ति। देव्यः। लेखनी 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 लेखन्यः। यथा एतस्य वाक्यमपि वक्तुं शक्नुवन्ति। सान्द्रमुद्रिकाः सन्ति। वदन्तु। सान्द्रमुद्रिकाः सन्ति हा। देव्यः सन्ति। लेखन्यः सन्ति। योजन्यः सन्ति। ताडनी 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 ताडन्यः सन्ति ताडन्य ताडन्य आम्। वेल्लनी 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 वेलन्यः सन्ति आम्। वेल्लन्यः सन्ति। शोभनम्। द्रोणी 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 द्रोण्यः सन्ति आम्। द्रोण्यः सन्ति। शोभनम्। ओदनदर्वी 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 ओदनदर्व्यः सन्ति आम्। ओदनदर्व्यः सन्ति। शोभनम्। उत्तमम्। नखकृन्तनी
नखकृन्तनी नखकृन्तनी नखकृन्तनी नखकृन्तन्यः सन्ति नखक्रन्दन्यः सन्ति अग्रे बाष्पस्थाली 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 बाष्पस्थाल्यः सन्ति ओम चालनी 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 चालन्यः सन्ति सन्ति मन्ये एतस्य सर्वस्यपि वाक्यस्य भवन्तः प्रयोगं कृतवन्तः एवमेव पठितवन्तः प्रथमस्तरे इति अहं चिन्तयामि। अत्र केवलं ततः इतोपि अग्रे शोधनी शोधन्यः सन्ति सङ्गणकानि सन्ति सङ्गणकं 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 सङ्गणकानि सन्ति नपुंसकलिङ्गे मकारः हलन्त भवति तथा तद्वत् एव मूलरूपेण नाम सर्वत्र न भवति किन्तु प्रायशः यथा फलं पुष्पं वाहनं तथैव अस्ति सङ्गणकं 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 सङ्गणकानि सङ्गणकानि नाम अत्र द्वारं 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 शोभनं वातायनं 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 वातायनानि सन्ति वातायनानि सन्ति वातायनानि सन्ति द्वाराणि सन्ति मानचित्रं चित्राणि सन्ति इदानीं यस्य नाम स्वीकरोमि सः एव वदेत् न अर्चना महोदय व्यजनानि सन्ति प्रवीण महोदय अङ्गुलीयकानि सन्ति नीरज महोदय युक्तानि सन्ति अग्रे पूजा महोदये दूरदर्शनानि सन्ति अमित महोदय उपनेत्रम् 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 उपनेत्राणि सन्ति तमं शोभनं ज्योत्सना महोदये आं महोदय कङ्कणानि सन्ति अभिषेक महोदय गृहाणि सन्ति धनराज सोलंकी महोदय कदली फलानि सन्ति आम शोभन अग्रे अस्ति दीप शाह महोदय पर्णानि सन्ति पर्णं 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 पर्णानि सन्ति शोभन सुरेखा महोदय कङ्कतं कङ्कतं कङ्कटं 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 कङ्कटानि सन्ति आयुष महोदय कन्दुकं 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 सन्ति पुनः वदतु पुनः कन्दुकानि सन्ति आम कन्दुकानि सन्ति उच्चारणं स्पष्टतया शुद्धं च भवेत् अत्र एकः प्रश्नः अस्ति कः प्रश्नः न और अण ये दोनों जैसे ग्रहाणी और पुस्तकानि तो ये न और अण कब आता है ऐसा कुछ कोई ये अट कुप्यांग नुम बवाये भी एक सूत्र है व्याकरण का नियम है जब आगे हम लोग पढ़ेंगे तृतीय स्तरम वयं पठिष्यामः तस्मिन् इतोपि विस्तृत रूपेण व्याकरणम् इतोपि आगमिष्यति आम् आम् महोदय तत् व्याकरणस्य नियमः अस्ति यदा किन्तु आरम्भिककाले
श्रुत्वा श्रुत्वा एव तत् तथा तस्य निर्णयं कर्तुं शक्नोति। हा, यथा रामः अस्ति चेत् रामेण, बालकः अस्ति चेत् बालकेन। श्रुत्वा श्रुत्वा एवमेव कत्र यथा कन्दुकानि सङ्गणकानि व्यजनानि कुत्र णकारः कुत्र नकारः भविष्यति तत्सर्वं ज्ञास्यम्। आम् महोदय। अमित जोशी महोदय किमपि वदति वा? महोदय एकं प्रश्नमस्ति एकः महोदय। प्रश्नः। पंचम पंचम कंदुकानि संति ऐसा बोला जाएगा ना, वो बराबर है ना? कुत्र कन्दुकानि सन्ति? 5 कंदुक है, हाँ, 5 कंदुकानि संति। आमाम्, उत्तमं। नाम चतुर्थः उपरि पञ्चतः आरभ्य समानमेव लिंगम भवति। 5 से लेकर के समान लिंग होता है। अब वह 19 अथवा 9 पर्यन्तं नपुंसकलिंगे, तदनन्तरं पुनः स्त्रीलिंगे भवति। 20तः आरभ्य 99 पर्यन्तं 99 20तः अथवा यदि 19 वदति चेत् 19तः 99 पर्यन्तं 99 पर्यन्तं स्त्रीलिंगे भवति। 100 न तर्हि 100तः अग्रे पुनः नपुंसकलिंगे। एकतः चतुर्मध्ये त्रिषु लिंगेषु अपि भवति। एकः एका एकं, द्वे द्वे, आम्, द्वौ द्वौ द्वे द्वे, त्रयः तिस्रः त्रीणि, हाँ, चत्वारः चतस्रः चत्वारि, हाँ, सर्वमपि अग्रे मिलिष्यति। सः देवः ते देवाः, सः देवः एकः अस्ति तथा च पुल्लिंगे अस्ति चेत् सः देवः। देवः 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 दूरे सन्ति। ते देवाः, ते के? ते के? हाँ, के देवाः? ते देवाः। शोभनम्। अग्रे पश्यामः। एषः व्याघ्रः, एते व्याघ्राः, एषः व्याघ्रः, एषः व्याघ्रः, एते व्याघ्राः, एते व्याघ्राः। समीपे भवति चेत् एषः, समझता हूँ सभी पढ़ चुके हैं ये सब ना। सः एषः, तर्हि दूरे अस्ति चेत् सः, समीपे अस्ति चेत् एषः। एषः व्याघ्रः, एते, दूरे अस्ति चेत् ते, समीपे अस्ति यतः एते व्याघ्राः। के व्याघ्राः? एते एते के व्याघ्राः? एते व्याघ्राः। एते व्याघ्राः। अस्तु, शोभनम्। माला, सा माला, माला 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 मालाः, ताः मालाः। काः मालाः? ताः मालाः। शोभनम्। मालाः काः? ताः काः? ताः माला। शोभनम्। द्विचक्रिका, एषा द्विचक्रिका। द्विचक्रिका, द्विचक्रिका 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 द्विचक्रिकाः। द्विचक्रिका द्विचक्रिकाः। एषा द्विचक्रिकाः। काः द्विचक्रिकाः? अत्र
धनराज महोदय भवता गृहात् ध्वनिः आगच्छति तत् भवान् म्यूट् कृत्वा एव वदतु। वदतु इति अहं न वदामि, न वदतु इति न वदामि, वदतु किन्तु म्यूट् भूत्वा एव भवतु, वदतु। लेखनी, सा सा लेखनी, लेखनी, सा लेखनी, ताः लेखन्यः लेखन्या ताः लेखन्यः, ताः लेखन्यः। शोभनम्। द्रोणी, एषा द्रोणी। इदानीम् अहं एताः द्रोण्यः, किं भविष्यति? एताः द्रोण्यः, एताः द्रोण्यः। शोभनम्, उत्तमम्। व्यजनं, तत् व्यजनं, तत् किम्? तत् व्यजनं तानि व्यजनानि तत् तानि व्यजनानि तानि व्यजनानि। शोभनम्, उत्तमं। भवन्तः सम्यक् बहु शीघ्रं ज्ञानं प्राप्नुवन्ति, न जानन्ति। शोभनम्, उत्तमं। कन्दुकं, तत् कन्दुकम्। इदानीं यस्य अहं नाम स्वीकरोमि सः एव वदेत्। यस्य अहं नाम स्वीकरोमि, दीपमहोदय वदिष्यति। तानि कन्दुकानि। तानि कन्दुकानि। शोभनम्। तु उत्तरमेव दृष्टम्। अङ्गुलीयकं, तत् अङ्गुलीयकम्। इदानीं वदिष्यति सुरेखा महोदय। सुरेखा महोदय। तानि तानि अङ्गुलिकानि। तानि मूल्यकानि, इदानीम् अङ्गुलिकानि। अङ्गुलीयकानि। अङ्गुलीयकानि। शोभनम्। इदानीम् अग्रे वदिष्यति, अग्रे तु अस्ति पुनः भिन्नः विषयः। भवान् भारतीयः, भवन्तः भारतीयाः। भवान् भारतीयः, भवन्तः भारतीयाः, भारतीयाः न? भवान् भक्तः। इदानीं वदिष्यति प्रवीण महोदय। भवन्तः भक्ताः। आम्, शोभनं। भवन्तः भक्ताः। अमित महोदय। भवान् पुरुषः, भवन्तः पुरुषाः। अर्चना महोदय। भवान् सज्जनः, भवन्तः सज्जनाः। नीरजा महोदय। भवान् नागरिकः, भवन्तः नागरिकाः। सुरेखा महोदय। भवान् देशभक्तः, भवन्तः देशभक्ताः। अभिषेक महोदय। अभिषेक महोदय। भवान् दृढ़ संकल्पः, भवन्तः दृढ़ संकल्पाः। अग्रे अस्ति भवती भारतीया। भवती भवत्यः भारतीयाः। भवत्यः भारतीयाः। तर्हि भवती भक्ता। पूजा शियोल जी वदतु। भवती भक्ता, भवत्यः भक्ताः। धनराज महोदय। भवती महिला, भवत्यः महिला। आम्, भवत्यः महिलाः। शोभनम्। अग्रे वदिष्यति ज्योत्सना महोदय। महोदय। भवती सज्जना, भवत्यः सज्जनाः। आशीष महोदय। आशीष महोदय। आयुष महोदय। हाँ महोदय। भवती नागरिका, भवत्यः नागरिकाः। शोभनम्। इदानीम् अमित महोदय भवान् वदतु। भवती देशभक्ता, भवत्यः देशभक्ताः।
शोभनम्। अर्चना महोदय। भवती दृढ़ संकल्पा भवत्यः दृढ़ संकल्पाः। शोभनम्। जननी जनन्यः, यथा भवती भवत्याः तथैव जननी जनन्यः। भवती जननी भवत्यः जनन्यः। भवती भगिनी। अमित महोदय। भवती भगिनी भवत्यः भगिन्यः। आम्। अग्रे प्रवीण महोदय। भवती गृहिणी भवत्यः गृहिण्यः। गृहिणी भवती गृहिणी। अस्तु उत्तमम्। नीरजा महोदय। भवती सखी भवत्यः सखी का क्या होगा सर? रक्षः। प्रयासं करोतु। उत्तरम् अहमेव वदिष्यामि तर्हि। भवत्यः सखन्याः। सख्यः सखी सख्यः। अब देखिए ईकार हटा देना है, आधा खा किए या और विसर्ग। गृहिणी गृहिण्यः, भगिनी भगिन्यः, जननी जनन्यः, घटी घट्यः, नदी नद्यः। भवत्यः सख्या। आम् भवत्यः सख्यः। शोभनम्। पूजा शियोल महोदय। पूजा महोदय वदतु। भवती प्रतिवेशिनी भवत्यः प्रतिवेशिन्यः। पुनः पुनः वदतु, उच्चारणं सम्यक् भवेत्। पुनः वदतु भवती। भवती प्रतिवेशिनी प्रति नहीं अस्ति, प्रति। प्रति हम्म। भवती प्रतिवेशिनी भवत्यः प्रतिवेशिन्यः। आम् शोभनम्। आयुष महोदय अग्रे। महोदय भवती अधिकारिणी भवत्यः अधिकारिण्यः। अमित जोशी महोदय। भवती मृदुभाषिणी भवत्यः मृदुभाषिण्यः। मृदुभाषिण्यः। आम् शोभनम्। महोदय एकः प्रश्नः अस्ति। वो स्लैड् एकः कृपया प्रश्नः, एकः दर्शयतु। हा। प्रतिवेशिनी से अर्थ किम्? पड़ोसी, महिला पड़ोसी। आम्। अहं भारतीया वयं भारतीयाः। नाम अत्र स्त्रीलिङ्गे अस्ति भारतीय, पुल्लिङ्गे भवति चेत् भारतीयः। अहं भारतीयः वयं भारतीयाः। अहं गायकः वयं गायकाः। अहं नायकः वयं नायकाः। अहं छात्रः वयं छात्राः। अहं नेता वयं नेतारः। नाम द्वितीयः अस्ति तस्य बहुवचनं, स्वस्य अपि बहुवचनम्, अहम् उत्तमपुरुषस्य बहुवचनं वयम्, एतदस्ति तु सामान्यमेव, अतः एतस्य बहुवचनं भारतीयः भारतीयाः भारतीया भारतीयाः न। तथानुगुणं वाक्यं स्वयमेव अपि वक्तुं शक्नुवन्ति, नवीनमपि वाक्यं। सुरेखा महोदय। अहं भक्ता वयं भक्ताः। शोभनम् उत्तमं। प्रवीण त्रिवेदी महोदय। अहं धीरा वयं धीराः। आम्। पूजा शियोल जी। अहं सज्जना वयं सज्जनाः। धनराज सोलंकी महोदय। अहं नागरिका वयं नागरिकाः। भवान् एवमपि वक्तुं शक्नोति अहं नागरिकः, यतोहि पुल्लिंग में विसर्गयुक्त होगा तो अहं नागरिकः वयं नागरिकाः। अस्तु शोभनम्। हाँ, ज्योत्सना श्रीनिवास महोदय। अहं देशभक्ता वयं देशभक्ताः।
अभिषेक वाजपेयी महोदय। आशीष त्रिपाठी महोदय। अच्छा, प्रवीण त्रिवेदी महोदय वदतु। अहम दृढ़ संकल्प वयम दृढ़ संकल्पाः। आं शोभनम्। अग्रे अस्ति कति। कति इति प्रश्नः सर्वदा बहुवचने भवति। जब ये प्रश्न पूछना होता है कितने, तो सदैव बहुवचने भवति प्रश्नः। यथा ज्ञानं नास्ति एकः अस्ति द्वौ स्तः अथवा बहवः सन्ति न, एतदर्थं प्रश्नः सर्वदा बहुवचने भवति। उत्तरं यथा भवति एकः अस्ति चेत् अस्ति, द्वौ भवता चेत् स्तः न, अनन्तरं सन्ति। अतः किन्तु प्रश्नः सर्वदा बहुवचने। यथा कति, अत्र चिन्तयन्तु भवतः गृहं न, अत्र एतानि वस्तूनि सन्ति, एतस्य अनन्तरमपि भवतां प्रकोष्ठे वस्तूनि सन्ति, तो तद् चिन्तयन्तु न। यथा अत्र 5 आसन्दाः सन्ति, तर्हि अहं पृच्छामि कति आसन्दाः सन्ति। प्रश्नः किं भविष्यति? यदि एकः अपि अस्ति, चिन्तयतु एकः आसन्दः, तर्हि तदापि प्रश्नः भविष्यति कति आसन्दाः सन्ति? एकः आसन्दः अस्ति। प्रश्न बहुवचन में ही होगा। उत्तर आपका जैसा है, एक वचन द्विवचन बहुवचन में परिवर्तित हो सकता है। प्रश्नः सदैव बहुवचने एव। ज्ञातवन्तः सर्वेपि मन्ये? ज्ञातवन्तः। आं महोदय। महोदयः सदैव बहुवचने सन्ति। किम्? इदानीम् एकमेकं वाक्यं भवतां प्रकोष्ठे किं किम् अस्ति? यथा कति व्यजनानि सन्ति? वदतु अमित जोशी महोदय, भवतः प्रकोष्ठे कति पुस्तकानि सन्ति? कति पुस्तकानि सन्ति? 7 पुस्तकानि सन्ति। अथवा भवतः गृहे चिन्तयतु, आवश्यकं नास्ति यत्र 7 एव सन्ति, लिखितं ते 7 एव। भवतः गृहे कति द्वाराणि सन्ति एतद् वदतु। महोदय, मम गृहे 7 पुस्तकानि सन्ति। पुस्तकानि सन्ति। मम गृहे 7 पुस्तकानि सन्ति। अस्तु। अर्चना महोदय, भवतः क्षम्यतां, भवत्याः गृहे कति व्यजनानि सन्ति? मम गृहे 5 व्यजनानि सन्ति। अस्तु। आशीष त्रिपाठी महोदय। आयुष द्विवेदी महोदय। हाँ, भवतः गृहे कति दूरवाण्यः सन्ति? मम गृहे 2 दूरवाण्यः सन्ति। तर्हि स्तः। दूरवाणी दूरवाण्यौ, तर्हि 2 दूरवाण्यौ स्तः, अथवा दूरवाण्यौ अपि वदति चेत् 2 इत्यस्य बोधः भवति, 2 इत्यस्य बोधः भवति। यतः मम गृहे दूरवाण्ये स्तः अथवा 2 दूरवाण्ये स्तः, दूरवाण्यौ स्तः, 2 दूरवाण्यौ। अस्तु, शोभनं। दीपशाह महोदय। महोदय, भवतः गृहे कति फलानि सन्ति? मम गृहे 6 फलानि सन्ति। 6 फलानि सन्ति। अस्तु, शोभनं। ज्ञातवन्तः सर्वेपि। स्यूतः, अग्रे पश्यामः। स्यूतः पुस्तकम्। पुस्तकं स्यूते अस्ति। पुस्तकं कुत्र अस्ति? स्यूते अस्ति। चषकः हस्तः। चषकः हस्ते अस्ति। चषकः कुत्र अस्ति? चषकः हस्ते अस्ति। चमसः स्थालिका। चमसः कुत्र अस्ति? स्थालिका अस्ति। चमसः स्थालिकायाम् अस्ति।
आम स्थालिका स्थालिकायां शोभनम् उत्तमम् द्रोणी कूर्चः द्रोणी कूर्चः कूर्चः कुत्र अस्ति जः द्रोण्याम् अस्ति कूर्चः द्रोण्याम् अस्ति शोभनम् इदानीं सर्वेपि म्यूट् भवन्तु अनावश्यक ध्वनिः न आगच्छेत् चालनी चमसः इदानीं वदिष्यति नीरज चौहान चमसे चालिन्या अस्ति न चमसः चालन्याम् अस्ति चालनी चालन्याम् जी जी चमसः चालन्याम् अस्ति तर्हि एतत् भवत्याः नीरज चौहान भवत्याः नाम अस्ति अथवा भवत्याः भवत्याः सर ए सर थोड़ा सा हिंदी में बोल लीजिए ये सर मैं नीरज चौहान आप अपनी आईडी से आती हैं या फिर आपकी जी अपनी अपनी आईडी चाहते हैं सर अस्तु अस्तु तदेव संशयः आसीत् जी चमसः चालन्याम् अस्ति चित्रं पुस्तकम् अग्रे वदिष्यति धनराज महोदय चित्रं पुस्तकेन अस्ति न म्यूट करोतु भवान् प्रवीण त्रिवेदी महोदय पुस्तकं कुत्र अस्ति अरे चित्रं कुत्र अस्ति चित्रं पुस्तके अस्ति हाँ यत्र आधारः तत्र सप्तमी आधारः अस्ति पुस्तकं न अतः पुस्तके अब इदानीं यथा आसन्दः आसन्दे हस्तः हस्ते स्यूतः स्यूते स्यूते ग्रन्थः ग्रन्थे ग्रन्थे देशः देशे देशे दीपः दीपे दीपे पुस्तकं पुस्तके भवनं भवने फलकं फलके वाहनं वाहने नगरं नगरे वस्त्रं वस्त्रे वस्त्रे अग्रे स्त्रीलिङ्गे एतस्य किञ्चित् वयं परिवर्तनमपि कुर्मः वा चिन्तयन्तु ग्रन्थः ग्रन्थे न एतस्य परिवर्तनं करणीयमस्ति ग्रन्थः पुस्तकालयः ग्रन्थः अस्ति पुस्तकालयः अस्ति ग्रन्थः कुत्र अस्ति पुस्तकालये अस्ति आम् ग्रन्थः पुस्तकालये अस्ति पुस्तकालये अस्ति आम्। उत्तरप्रदेशः भारतदेशः अस्ति उत्तरप्रदेशः कुत्र अस्ति आम् शोभनं दीपः अस्ति प्रकोष्ठः अस्ति दीपः कुत्र अस्ति दीपः आम् शोभनं नाम वयं परिवर्तनं कथं करणीयं तदपि आवश्यकं नास्ति यत् स्लैड् मध्ये दत्तमस्ति तदेव कुर्मः न नवीनमपि वाक्यं निर्मामः भवनं क्रीडाक्षेत्रं न वाटिका पुष्पं क्षम्यतां वाटिका पुष्पं पुष्पं वाटिके वाटिकायाम् अस्ति वाटिकायाम् अस्ति अब एतस्य चिन्तनं भवन्तः कुर्वन्तु यत् आधारः कुत्र भविष्यति वाटिकायाम् अथवा पुष्पे इति चिन्तयन्तु न यदि भवनम् अस्ति चेत् भवनम् अस्ति पुष्पम् अस्ति तर्हि पुष्पं भवने अस्ति किन्तु वाटिका अस्ति पुष्पम् अस्ति तर्हि पुष्पं वाटिकायाम् अस्ति अस्तु ज्ञातवन्तः न एतावत्पर्यन्तम् अग्रे चलामः माला मालायां सभा सभायां शाखा शाखा पत्रिका पत्रिकायां
संचिका, संचिका, उत्पीठिका, उत्पीठिका, एवमेव एतत् अच्छा किञ्चित् अत्र परिवर्तनं लेखनी, लेखन्याम्, घटी, घट्याम्, नदी, नद्यां, नद्यां, सूची, शुच्यां, कर्तली, कर्तव्याम्, कूपी, कूप्यां, लेखनी लेखन्यां, अभवत्। अब इदानीम् एतेषां वाक्यप्रयोगं कथं कुर्मः न? यथा राजा अस्ति, सभा अस्ति न? तर्हि राजा कुत्र अस्ति? राजा सभायाम् अस्ति, राजा सभायाम् अस्ति। शोभनम्। फलम् अस्ति, शाखा अस्ति। फलं कुत्र अस्ति? फलं फलं शाखायाम् अस्ति। घटी अस्ति, हस्तः अस्ति। घटी कुत्र अस्ति? घटी हस्तेन अस्ति। हस्ते अस्ति। हस्तेन किमर्थं? हस्ते अस्ति। घटी हस्ते अस्ति न? पुनः पूरणी अस्ति, लेखनी अस्ति। पुनः पूरणी अस्ति, पुनः पूरणी लेखन्याम् अस्ति। शोभनम्, उत्तमम्। भवन्तः इत्युक्ते अवगतवन्तः सर्वेपि। यतोहि द्वितीयस्तरं पठन्ति यतः किञ्चित् तादृशं भवेत् वाक्यं न? एतत् सर्वं तु वयम् अभ्यासं कृतवन्तः, बोधस्य आवश्यकता अत्र नास्ति न? PDF अहं प्रेषयिष्यामि, भवन्तः पश्यन्तु। किञ्चित् एकं वाक्यम् अथवा वाक्यद्वयं पश्यामः। यथा अर्चकः मन्दिरम् अस्ति। अर्चकः कुत्र अस्ति? अर्चकः मन्दिरे अस्ति। अर्चकः मन्दिरे अस्ति। आधारः अर्चकः, अर्चके तु न भविष्यति। मन्दिरः मन्दिरे, अर्चकः पूजकः न? अथवा ब्राह्मणः, यः कोऽपि अर्चनां करोति, पूजां करोति, सः एव न? बालकः अथवा युवकः भवनम् अस्ति। युवकः कुत्र अस्ति? युवकः भवने अस्ति। शोभनम्। तथैव वार्ता पत्रिका अस्ति। वार्ता कुत्र अस्ति? वार्ता पत्रिकायाम् अस्ति। शोभनम्। उपनेत्रम्। इदानीं पेटिकानां मुखं यदि कुर्मः चेत् किं भविष्यति? उपनेत्रं मुखम् अस्ति अथवा नासिका? पेटिकायां नेत्रं मुखे अस्ति। यदि नासिका अस्ति, उपनेत्रं नासिका अस्ति। उपनेत्रं नासिकायाम् अस्ति। उपनेत्रं नासिकायाम् अस्ति। शोभनं, सम्यक्। मषी लेखनी अस्ति। मषी कुत्र अस्ति? प्रधानमंत्री अयोध्या अस्ति। अयोध्यायाम्, अयोध्या अयोध्यायाम् न? अथवा भगवान रामः अयोध्या अस्ति। भगवान रामः कुत्र अस्ति? अस्तु। अथवा चलतु अग्रे चलामः तावत् न? अन्तिमं वाक्यं पश्यामः। पुष्पं पुष्पाधानि। पुष्पाधानि जानन्ति? पुष्पं पुष्पधान्ये धान्याम् अस्ति। पुष्पाधानि किम् अस्ति? वदन्तु, कोऽपि वदेत्। फ्लावर पॉट। हाँ,
वो रखे जाए। हाँ, गुलदस्ता, सम्यक्, फ्लावर पॉट या फिर गुलदस्ता। तर्हि पुष्पं पुष्पाधान्याम् अस्ति, शोभनम्। इदानीम् अभ्यासं यथा वयं तावत् पठितवन्तः, मीनः कुत्र अस्ति? मीन नद्याम् अस्ति। अत्र वाक्यानि सन्ति, एवमेव भवन्तः नवीनं वाक्यं रचयित्वा वदन्तु। नवीन वाक्य आप लोग बोलिए, इन वाक्यों को छोड़ करके कुछ। यह अहम गृहे अस्ति। अहम गृहे अस्मि। अस्मि अस्मि। हाँ, शोभनम्। अन्यः अभिषेक महोदय, अमित जोशी अहम कार्यालये अस्तु, भवान कार्यालये अस्ति। अब नाम, अब कोई घर में है, कोई कार्यालय में है, इसी प्रकार से न नवीनं वाक्यं भिन्नं किंचित भवेत्। वाक्यं वाक्ये दोषः नास्ति, किंतु भिन्नता भवेत्। अमित जोशी महोदय। अलङ्काराः सन्दूकेन पेटिका अलङ्कारं भवति चेत् अलङ्काराणि पेटिकायां सन्ति। शोभनम्, उत्तमं, नवीनं वाक्यं, शोभनम्। अग्रे वदिष्यति अर्चना महोदय। पुस्तकानि पुस्तकालये सन्ति। आम्, उत्तमं। पूजा सियोल महोदय। पूजा सियोल महोदय। वाक्यानि दूरवाण्यां सन्ति। ओ, शोभनम्, उत्तमं। सुरेखा महोदय। अहं पाकशालायाम् अस्मि। उत्तमं। रंजना सिंह महोदय। रंजना महोदय। अस्तु। आयुष द्विवेदी महोदय। महोदय, भवान् गृहे अस्ति। भवान् गृहे अस्ति, शोभनम्, उत्तमम्। अत्र पश्यन्तु, ज्ञानं पुस्तकं। ज्ञानं कुत्र अस्ति? ज्ञानपुस्तके अस्ति। फलं कुत्र अस्ति? फलं अस्ति। अस्तु। दीप सा, अन्ये सर्वे म्यूट कुर्वन्तु। दीप सा महोदय वदिष्यति। छात्रः विद्यालयः। छात्रः विद्यालये अस्ति। छात्रः विद्यालये अस्ति, शोभनम्, उत्तमम्। अग्रे वदिष्यति अर्चना महोदय। चालकः यानम्। चालकः याने अस्ति। आम्। आशीष त्रिपाठी महोदय। वैद्यः आसन्दः। आशीष महोदय वदति एव न? अस्तु, भवतु नाम। सुरेखा महोदय, भवती वदतु। वैद्यः आसन्दः। वैद्यः आसन्दे अस्ति। अस्तु, शोभनम्। चित्रं पाठः। आयुष द्विवेदी जी। चित्रं पाठः। आं महोदय, चित्रं पाठे अस्ति। चित्रं पाठे अस्ति, शोभनम्। चलतु अग्रे चलामः। अत्र पश्यन्तु, पनसं न पनसफलम्। तर्हि पनसानि वृक्षे सन्ति। पनसानि कुत्र सन्ति? पनसानि वृक्षे सन्ति। पनसम् इत्युक्ते कटहल् न? तर्हि पनसानि अत्र पश्यन्तु, बहूनि सन्ति फलानि। लेखनी कुत्र अस्ति? चित्रं दृष्ट्वा एकम् एकं वाक्यं वदतु। लेखनी हस्तेन अस्ति। न हस्तेन महोदय, हस्ते अस्ति। हस्ते। अर्चना महोदय, भवती वदतु अग्रिमं वाक्यम्। कुक्कुरः गृहे अस्ति। न, गृहे तु अस्ति एव। अत्र अधः किमपि पश्यतु, उत्पीठिका अथवा नाम शय्या अथवा कटः, एवं किमपि उक्तम्। कुक्कुरः शय्यायाम् अस्ति। शय्यायाम् अस्ति, शोभनम्। हाँ, आयुष जी। महोदय, हाँ, अग्रिमं तृतीयं वाक्यं वदतु।
तारागणः आकाशे अस्ति सन्ति। तारागणः, गणः इति वदति चेत् एकवचने भवति न, अथवा ताराः न, ताराः एव वदतु। आमां ताराः आकाशे अस्ति सन्ति न, अस्तु। दीप साह महोदय। महोदय। चित्रं दृष्ट्वा एकं वाक्यम्। मीनः समुद्रे अस्ति। जले, जलं समुद्रेऽपि सम्यक्, समस्या नास्ति। मीनाः समुद्रे सन्ति, अस्तु शोभनम्, अथवा मीनाः जले सन्ति, उत्तमं। धनराज सोलंकी महोदय। जी गुरुजी। चित्रं दृष्ट्वा वाक्यं वदतु। पुस्तकाः, अलमारी को क्या कहेंगे? पुस्तका, अत्र तु पुस्तकालयः अस्ति न, तर्हि पुस्तकं पुस्तकालयः। पुस्तकः पुस्तकालयाम् अस्ति। इतोपि प्रयासं करोतु, अन्यः कश्चित् वदिष्यति। ज्योत्सना श्रीनिवासन महोदय। आं महोदय। एतदेव वाक्यं वदतु, किं भविष्यति, सम्यक् करोतु। 15 को क्या कहते हैं? वानरः। वानरः वृक्षे अस्ति। अस्तु। नीरज चौहान महोदय। जी सर। पुस्तकानि पुस्तकालयः। पुस्तकाः पुस्तकालये सन्ति। पुस्तकानि पुस्तकालये सन्ति, अस्तु। पूजा सियोल महोदय, यथात्र एक तथा पूर्वं वयं पश्यामः, वानरः शाखा, तर्हि वानरः शाखायाम् अस्ति। अग्रे पूजा सियोल महोदय वदतु। यानं वनेः अस्ति। वनेः, यानं मार्गे अस्ति। यानं मार्गे अस्ति, शोभनं। प्रवीण त्रिवेदी महोदय। कुछ इस तरह खाना रखा। मार्जार स्यूते अस्ति। स्यूतः नास्ति, उपाहनम्। अच्छा, उपानं न दृष्टवान्। उपाहनम्, जूता। उपाहने, मार्जार उपाहने अस्ति। आम्, शोभनम्। अग्रे सुरेखा महोदय। बिडालः स्यूते अस्ति। बिडालः नास्ति अत्र, अत्र अस्ति गणेशः अथवा मूर्तिः। मूर्तिः पेटिकायाम् अस्ति, अथवा पात्रं पात्रे अस्ति। मूर्तिः पात्रे अस्ति। इदानीम् अग्रे चलामः। अद्य मङ्गलवासरः, श्वः बुधवासरः, परश्वः गुरुवासरः, प्रापरश्वः शुक्रवासरः। अद्य मङ्गलवासरः, ह्यः सोमवासरः, परह्यः रविवासरः, प्रापरह्यः शनिवासरः। अद्य तु अस्ति रविवासरः, अतः वयं ततः आरम्भं कुर्मः। अद्य रविवासरः, श्वः सोमवासरः, परश्वः मङ्गलवासरः, प्रापरश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रापरह्यः गुरुवासरः। तर्हि एवमेव कः वदिष्यति? हस्तमुत्थापयेत्। अहं वदिष्यामि। अस्तु, अमित जोशी महोदय। अद्य चिन्तयतु, अद्य अस्ति गुरुवासरः। अद्य गुरुवासरः, श्वः शुक्रवासरः, परश्वः शनिवासरः, प्रपरश्वः रविवासरः, ह्यः बुधवासरः,
परह्यः मंगलवासरः प्रपरह्यः सोमवासरः। परह्यः प्रपरह्यः अस्तु। पूजा सियोल महोदय, अद्य अस्ति शनिवासरः। अद्य शनिवासरः, श्वः रविवासरः, परश्वः सोमवासरः, प्रप्रश्वः मंगलवासरः। अद्य शनिवासरः, ह्यः शुक्रवासरः, परह्यः गुरुवासरः, प्रपरह्यः बुधवासरः। शोभनम्। इदानीम् अन्तिमरूपेण कः वक्तुम् इच्छति? एकः कोऽपि अन्यः अपि वदेत्। सुरेखा महोदय, भवती वदतु। अस्तु, अभिषेक वाजपेयी महोदय हस्तम् उत्थापितवान्। अभिषेक महोदय वदतु, अनन्तरं सुरेखा महोदय वदिष्यति। अद्य रविवासरः, श्वः सोमवासरः, परश्वः मंगलवासरः, प्रप्रश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रपरह्यः गुरुवासरः। अस्तु, इदानीं वदिष्यति प्रवीण त्रिवेदी महोदय। अद्य चिन्तयतु, अथवा अग्रे चलामः किञ्चित् इतोपि। गणेशस्य दिनचर्या का अस्ति न? गणेशः 5 वादने जागरणं करोति, सपाद 5 वादने दन्तधावनं करोति, सार्ध 5 वादने योगासनं करोति, सार्ध 6 वादने स्नानं करोति, 7 वादने पूजां करोति, पादोन 8 वादने अल्पाहारं करोति, 8 वादने अध्ययनं करोति, पादोन 10 वादने विद्यालयं गच्छति, सार्ध 4 वादने गृहम् आगच्छति, अथवा गृहात् आगच्छति, विद्यालयात् गृहम् आगच्छति, समीचीनमस्ति। सपाद 5 वादने क्रीडाङ्गणं क्रीडाङ्गणे क्रीडति, पादोन 9 वादने दूरदर्शनं पश्यति, 10 वादने निद्रां करोति। तर्हि एवमेव भवान् कदा किं करोति न? एतत्तु अभवत् गणेशस्य दिनचर्या। भवान् कदा किं करोति? एवमेवम् एकम् वाक्यं वदन्तु। हाँ, प्रवीण महोदय एकं वाक्यं वदतु। एकमेकं सर्वेपि वदिष्यन्ति कर्मशः। अहं 5 वादने जागरणं करोमि। अस्तु, भवान् 5 वादने जागरणम्। अत्र जरूरी नहीं 5 बजे लिखा है तो 5 वादने जागरणं करोति। नवीनं वाक्यमपि वक्तुं शक्नुवन्ति। सुरेखा महोदय। 7 दन्तधावनं करोमि। अस्तु, शोभनं। पूजा सियोल महोदय। अहं 10 वादने पुस्तकालये गच्छामि। पुस्तकालयम्। अस्तु, नीरज चौहान महोदय। जी सर। अहं पादोन 6 वादनं स्नानं करोमि। पादोन 6 वादने स्नानं करोमि। एहं स्थाने अहम् अकारः अस्ति। अस्तु, ज्योत्सना श्रीनिवासन महोदय। ज्योत्सना महोदय, शीघ्रं एकं वाक्यं वदन्तु, समापयामः। हाँ। सार्ध 9 वादने क्षेत्रं गच्छामि। उत्तमं। धनराज सोलंकी महोदय। अहं सपाद 7 वादने कार्यालयं कार्यालयं गच्छामि। हाँ, दीपशाह महोदय। अहं सार्ध 7 वादने योगासनं करोमि। आयुष द्विवेदी महोदय। आं महोदय, अहं सार्ध 7 वादने अर्चनं करोमि। अर्चनां करोमि। अर्चनाम्। आशीष त्रिपाठी महोदय। वस्तु महोदय तु वदिष्यति एव न। अर्चना महोदय। अहं सार्ध 8 वादने भोजनं पचामि। अमित जोशी महोदय। अहम् 11 वादने आपणे गच्छामि। आपणं गच्छामि। अभिषेक वाजपेयी महोदय। अहं सार्ध 9 वादने अल्पाहारं करोमि।
अस्तु सार्धनववादने अल्पाहारं करोति। भोजनं कदा करिष्यति महोदय? प्रातःकालस्य अथवा सायङ्कालस्य? 2 बजे। ओ अस्तु, 2 करोति। अहं चिन्तितवान् अन्यं किमपि। चलतु तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः, पुनर्मिलामः। नमो नमः। नमो नमः। नमो नमः। सर्वेभ्यः शुभरात्रिः। शुभरात्रिः।